श्रीचन्द्रशेखरेन्द्र सरस्वती स्तुति श्रुति स्मृति पुराणोक्त धर्ममार्गरतं गुरुं। भक्तानां हितवक्तारं नमस्य चित्तशुद्धये अद्वैतानन्दभरितं साधूनामुपकारिणम् सर्वशास्त्रविदं शान्तं नमस्य चित्तशुद्धये धर्मभक्तिज्ञानमार्गप्रचारे प्रचारे अनुग्रहप्रदातारं नमस्ये चित्तशुद्धये भगवत्पादपादाब्ज विनिवेशित चेतसः श्रीचन्द्रशेखरगुरो प्रसादो मयि जायताम् चेष्टतीर्थकथाभिज्ञ चिदानन्दविग्रहः चन्द्रशेखर्यवर्यो मे सन्निधत्ता सदाहृदि भूषणे वेदशास्त्राणां दत्तचित्तमहर्निसं क्षेत्रयात्रारतं वन्दे सद्गुरुं चन्द्रशेखरम् वेद ज्ञान वेदभाष्यज्ञान् कर्तुं यस्य समुद्यमः गुरोर्यस्य महादेवक्तं वन्दे चन्द्रशेखरम् पाणिवाचक गोदादिभक्तिवागं हृदैर्भृशम् बालानां भगवद्भक्तिं वर्धयन्तं गुरुं भजे लघुपदेशैर्नास्तिक्यभावमर्दन स्मितमुखं शान्तं प्रणतोऽस्मि जगद्गुरुम् विनयेन प्रार्थयेऽहं विद्यां बोधय मे गुरो मार्गमण्यं न ना जानेऽहं भवन्तं शरणं गतः इति सम्पूर्णम्